सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। जैन धर्मस्य अन्तिमः तीर्थङ्करः महावीरः। तस्य इयं कथा अस्ति। सः शुद्धोदनमहाराजस्य त्रिशलायाः च पुत्रः। तस्य जन्मान्तरं महाराजस्य प्रसादे राज्ये च धनधान्यादीनाम् अतीव वृद्धिः सञ्जाता। तेन कारणेन तस्य वर्तमानः इति नाम कृतं मातापितृभ्याम्। एकदा सः वर्तमानः मित्रैः सह आमलकी नामिका क्रीडां क्रीडितुं वनं गतवान्। तस्यां क्रीडायां वृक्षः आरोढव्यः भवति। तस्मिन् दिने क्रीडायां बालैः एवं पन्नः कृतः यत् अस्मासु यः प्रथमं वृक्षाग्रम् आरोहति सः बालः क्रीडायां विजेता भवति। तं विजेतारं पराजिताः सर्वे बालाः क्रमपूर्वकं स्वकन्दरे स्थापयित्वा वने भ्रामयन्ति इति। बालाः क्रीडानिराताः भवन्। अत्रान्तरे इतः स्वर्गलोके इन्द्रेण वर्तमानस्य एवं प्रशंसा कृता। वर्तमानसमये जगति वर्तमानसमः धैर्यवान् पुरुषः कोऽपि नास्ति। तस्य धैर्यं महत् अद्भुतं च इति। इन्द्रस्य मुखात् एवंविधा प्रशंसा श्रुत्वा कश्चन देवः वर्तमानस्य धैर्यं परीक्षितुं भूलोकमागतवान्। सः बालरूपं धृत्वा एतैः बालैः सह क्रीडितुं प्रवृत्तः। क्रीडायां वर्तमानस्य एव जयः अभवत्। फलानुसारं बालाः सर्वे वर्तमानं स्वकन्दरे आरोप्य वने भ्रमणं कृतवन्तः। बालरूपधरः सः देवः अपि वर्तमानं स्वकन्दरे आरोप्य वने भ्रमणम् आरब्धवान्। सुदूरे गत्वा सः देवः वर्तमानं भाययितुं स्वशरीरं करालं भयानकं पिशाचकारं च अकरोत्। तदा अन्ये सर्वे बालाः तं तदाविधरूपं दृष्ट्वा भीताः सन्तः पलायनं कृतवन्तः। तेन देवेन मनसि विचारयितुं यत् एषः वर्तमानः अपि मम भयानकं रूपं दृष्ट्वा भीतः भविष्यति इति। किन्तु वर्तमानः बाल्ये अपि निर्भीकः आसीत्। सः लेशमात्रमपि भयं न अनुभूतवान्। सः मुष्ट्या तं पिशाचरूपधरं देवं शिरोभागे लीलया ताडितवान्। तस्य वज्रमुष्टिप्रहारेण सः देवः जर्जरीभूतः। तस्य सर्वेपि मदः गलितः। सः विनयेन उक्तवान्, अहो वर्तमान, भवतः वयः अल्पं, किन्तु भवतः धैर्यं सत्वं च उद्धितं। विश्वे भवत्समः कोऽपि धैर्यवान् सत्यवान् च नास्तीति सत्यमेव। भवान् बालः अपि महावीरः इति। ततः लोकाः वर्तमानं महावीरशब्देन निर्दिष्टवन्तः। तदा प्रभृति वर्तमानस्य महावीरे इति नाम अभवत्। तदेव नाम विश्वे सर्वाधिकं प्रसिद्धं जातम्।